श्रीमात्रे नमः ॐ ॐक्रधारिण्ये नमः ॐ धीचक्रस्वरूपिण्ये नमः ॐ श्रीचक्रसाम्राज्यपालङ्करे नमः ॐ नमः ॐ श्रीपद्मावत्यै नमः ॐ श्रीपद्मावासिन्ये नमः ॐ कमलाय नमः ॐ विमलाय नमः ॐ प्राकृत्यै नमः ॐ विकृत्यै नमः ॐ मनङ्गाय नमः ॐ अव्ययाय नमः ॐ नायिकाय नमः ॐ ॐ त्रिलोकाय नमः ॐ त्रिलोकसञ्चारिण्यै नमः ॐ शान्ताय नमः ॐ कान्ताय नमः ॐ दिद्रनिवारिण्यै नमः निवारिण्ये नमः ॐ नमः ॐ सर्वदुःखहरिण्ये नमः ॐ हस्तैश्वर्यप्रदायिन्ये नमः ॐ नवग्रहस्वरूपिण्ये नमों नवग्रहनायिकायै नमः ॐ जगच्छननैत्रिलोकमाता श्रीशक्ति ॐ शक्ति ओं मैं ह्रीं श्रीं श्रीं मात्रे नमः ॐ श्री दक्षिणकालिका श्रीदक्षिणकालिकामातायै नमः ॐ श्री नमः ॐ श्री श्रीमहालक्ष्मिने नमः ॐ श्री श्रीपद्मावत्यै नमः ॐ श्री पद्मालयाय नमः ॐ श्री नमः ॐ सरस्वत्यै नमः ॐ श्री श्रीमहागणाधिपतये नमः हरि ओम् ॐ श्रीगुरुदक्षिणामूर्तये नमः ॐ श्रीमातृ नमः ॐ श्रीसुब्रह्मण्येश्वरस्वामिने नमः ॐ श्रीराम जय राम दशरथ रामरदुकुलसोम ीत राम जानकि राम श्रीरामाञ्जनेय ॐ सकलदेवताव्यो नमः शान्ति शान्ति शान्तिः